सुस्मिता नाम्न्याः पूर्वाषाढानक्षत्रे श्रीकृष्णशास्त्री नामधेयश्रासनक्षत्रे अन्नपूर्णा अन्नपूर्णा नामधेयस्य अश्वने नक्षत्रे मम यजमानस्य सकुटुम्बस्य सपरिवारस्य सबान्धवस्य अस्माकम् आत्मनः श्रुते स्मृते प्राणोक्त वेदोक्त शास्त्रोक्त पुण्यप्रप्राप्त्यर्थं धर्म अर्थकाममोक्षतकृतिविस्तृतार्थ फलप्राप्त्यर्थं विशेषतः श्रीजगदम्बा भगवती महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका स्वरूपिणी श्रीकाशी भगवती श्री अन्नपूर्णेश्वरी चरणारविन्दम् अनुग्रह कृपा फलप्राप्त्येतं सौभाग्य अमृत पंचामृत अभिषेकेन श्री सूक्त विधानेन नानानां गोत्राय ब्राह्मणानां सहायेन अहं करिष्ये नाम्यात्रहेतं सुकृतिनां भवनेश्वरस्य लाभार्थनां प्रतधियामृतेत बुद्धे तृकाददां कुलजन प्रभवत्य लज्जां तां तामृतात्मकरुणां तरङ्गदाक्षेन्द्रहृतवादां कृतवानुतापुत्तस्तां मणिपादविराजतामैव विभावे भवान् विद्युद्यावतमप्रभामुकृतेष्टं दत्तविराजेतुकृतदत्ताविराजेविदामत्तैतक्रगदाद्वैरुपिष्टकां दातुं दुर्गां त्रिनेत्रां भजे ॐ भृण्णवन ॐ भृण्णवन वेदो मावहाम् श्रियं लोके दीपतिष्ठामदारां तां भक्तदेवेन्दरणमहं प्रबध्य रक्षमन्मयनश्चतां तां मृडे आदित्यवर्णे तवदाद्यदात मनस्तरे तवच्छोकविल्लभः कृष्णफलां कृपाप्नन्तु मायाकरायास्तवाह्यास्तुवां देवकाकेतश्चाभिनाथः प्रादुर्भोताकराकरणे ऋक्षिबाधां देशाभक्ते नाशयाम्यहमभोजन्द्रविद्धिन्दा सर्वान्मे गृहा गन्धद्वारान्तरा दत्तां सुक्तान्तरेतरे सर्वभूतानां तामिह श्रीकामा सततमिन्दते सर्वमङ्गलमाङ्गल्ये शिवे सर्वाद्भुताधिके सरिण्ये त्र्यम्बके गौरे नारायणी नमोऽस्तु ते गङ्गे च युम्ने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी. మీకు వెనుక మా వీడియోస్ నచ్చినట్టయితే లైక్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.